नारायणीयम् अध्याय 22 षष्ठस्कन्धपरिच्छेदः अजामिलोपाख्यानं वंशस्थम्। अजामिलो नाम महिषुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां धाम्ने नमः। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनर्दधौ भवन्नामयुते सुते रतिं सत्याय नमः। समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत्स्मृतिवासना बलाज्जुहाव नारायणनामकं सुतं सत्यपराक्रमाय नमः। दुराशयस्यापि तदा त्वनिर्गता त्वदीय नामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीय पार्षदाश्चतुर्भुजा पीतपटा मनोहराः निमिषाय नमः। अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुर्दुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् अनिमिषाय नमः। भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशामिति प्रभो त्वत्पुरुषा बभाषिरे सृग्विणे नमः। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीमिति प्रभो त्वत्पुरुषा बभाषिरे वाचस्पतय उदारधिये नमः। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेरिति प्रभो त्वत्पुरुषा बभाषिरे अग्रण्ये नमः। नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यगौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदानिति प्रभो त्वत्पुरुषा बभाषिरे ग्रामण्ये नमः। इति रीतैर्याम्यभटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ श्रीमते नमः। स्वकिङ्करावेदनशङ्कितो यमस्त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिशिक्ष दुच्चकैः सदैव वातालयनाथ पाहि माम् इति सैकं 22 दशकं समाप्तं। नारायण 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 नारायण